श्रीविष्णुमाया महामन्त्रस्य शक्तिसमोहनऋषिः ऐश्वर्यपदविगायत्री चन्द्रः श्रीकामरूपी महाविष्णुरुपेतः क्लां बीजं क्लीं शक्तिः ॐ कीलदं मम सर्वमादक्षयाति रामार्थसिद्धर्थे मोक्षसिद्धर्थे च देवीयोगः रामङ्गुष्टाभ्यां नमः क्लीं कर्जनिभ्यां नमः क्लूं मध्यमाभ्यां नमः क्लैं अमिगाभ्यां नमः क्लौं कनिष्ठिकाभ्यां नमः क्लाजयवर्धनं वजेदरतलगः पुष्टाभ्यां नमः एवं हृदयादिन्यासः ॐ ह्रीं ह्रीं श्रीं विष्णुशक्त्यै नमः ॐ ह्रीं ह्रीं श्रीं विष्णुशक्त्यै नमः ॐ ह्रीं ह्रीं श्रीं विष्णुशक्त्यै नमः उयारमणमों श्री विष्णुमायै नमः